इयम् आकाशवाणी प्रस्तूयते अस्माकं साप्ताहिकः कार्यक्रमः संस्कृतसौरभम् इति। नमस्ते। आकाशवाणी देहली इयम् अधुना संस्कृतवार्तायां भवन्तः भवत्यः श्रोष्यन्ति संस्कृतदिवसम् अधिकृत्य विशेषवार्ताः। वार्ताकाराः सन्ति डॉक्टर विजेन्द्र सिंहः, सहायकाचार्यः, संस्कृत एवं प्राच्यविद्या अध्ययन संस्थानं जवाहरलाल नेहरू विश्वविद्यालयः नवदेहली। अहो मित्रवर्याः, संस्कृतदिवसस्य विषये तु भवन्तः भवत्यः जानन्त्येव। कियन्मधुरा सरला अमृतमयी वाणी विद्यते इयं संस्कृतभाषा। यदापि अस्माभिः अस्याः वाचनं पाठनं पठनं श्रवणं वा क्रियते तदा ज्ञायते यत् कियत् लालित्यं वर्तते अस्यां भाषायां। कार्यक्रमे अस्मिन् अद्य केचन श्लोकानां माध्यमेन अथवा कवितापाठमाध्यमेन अस्याः भाषायाः महत्ताम् अत्र भवतां सर्वेषां समक्षे श्रवणार्थं, विचारार्थं, मोदनार्थं वा प्रस्तूयते मया। भवन्तः भवत्यः जानन्त्येव यत् ज्ञानविज्ञान विपुला इयं भाषा संस्कृतं। संसारस्य प्राचीनतमा भाषा इयं संस्कृतं। सर्वासां भारतीयभाषाणां जननीत्वेन स्वीक्रियते। अधुना श्लोकमाध्यमेन, कवितापाठं माध्यमेन वा अत्र भवतां समक्षे किञ्चित् उच्यते मया। तत्र प्रथमे श्लोके पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। अत्र संस्कृतस्य मातृत्वेन स्मरणम् अस्मिन् श्लोके क्रियते। एकदा पुनः श्रूयताम्। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। अग्रिमे श्लोके संस्कृतस्य कृते जीवः, संस्कृतस्य कृते मनः, आत्मानम् आहूतं मन्ये, वन्दे संस्कृतमातरम्। अत्र अस्मिन् श्लोके संस्कृतस्य कृते अस्माकं संस्कृतज्ञानां कर्तव्यानां विषये निगदितम् अस्ति। मित्रवर्याः, अद्यत्वे जनाः प्रायशः चिन्तयन्ति यत् बहु काठिन्यं वर्तते संस्कृतसम्भाषणे, परञ्च एवं नास्ति। पश्यन्तु, श्लोके अस्मिन् यथा निगदितम् अस्ति, कथितम् अस्ति, विचारितम् अस्ति, ज्ञापितम् अस्ति। सुरससुबोधा विश्वमनोज्ञा, ललिता रिद्ध्या रमणीया, अमृतवाणी संस्कृतभाषा, नैव क्लिष्टा न च कठिना, नैव क्लिष्टा न च कठिना। अन्यच्च अग्रिमे श्लोके अमृतं संस्कृतं मित्र, सरसं सरलं वचः, एकतामूलकं राष्ट्रे, ज्ञानविज्ञानपोषकम्। अस्मिन् श्लोके अपि संस्कृतस्य सारल्यं ज्ञापयन्ति। तथा च का आवश्यकता वर्तते संस्कृतस्य। अन्यच्च राष्ट्र एकतायैरपि संस्कृतस्य आवश्यकता वर्तते इति सर्वे जानन्ति एव। जानन्त्यपि अन्यच्च स्वीकुर्वन्त्यपि। एवमेव अस्याः भाषायाः विषये निगदितमस्ति अस्माकं परम्परायां। भाषासु मुख्या मधुरा दिव्या गिरवाण भारती, तस्या हि काव्यं मधुरं, तस्मादपि सुभाषितम्। एवमेव गेहे गेहे संस्कृतभाषा, भवतात् पुनरपि वाणी, राष्ट्रकुलानां धर्मधराणां, जानवतां कल्याणी। काव्यादर्शे अपि विचारितम् अस्ति। तत्र संस्कृतस्य विषये कथयन्ति यत् इयं भाषा दैवीवाक् अस्ति, यतो हि महर्षिभिः अन्वाख्याता प्रयोज्या अस्ति। तत्र काव्यादर्शे उक्तम् अस्ति, संस्कृतं नाम दैवीवाक् अन्वाख्याता महर्षिभिः। अधुना केचन श्लोकानां माध्यमेन, कवितापाठमाध्यमेन अन्यदपि किञ्चित् श्रावयते मयात्र। संस्कृतस्य प्रसाराय कुरु संस्कृतभाषणं, समक्षम् इह कर्तव्यं जनानां नहि संशयः। अद्यत्वे वयं संस्कृतस्य सम्भाषणार्थं, तस्य प्रचारार्थं सर्वैः विचारः क्रियते। तस्मात् कारणात् अस्मिन् श्लोके मया निगदितम् अस्ति
यत् संस्कृतस्य प्रचारार्थं संस्कृतस्य भाषणस्य सम्भाषणस्य आवश्यकता वर्तते। अन्यच्च सर्वैरपि कर्तव्यं। न केचन जनाः यदि कुर्वन्ति तदा संस्कृतस्य प्रचारः प्रसारः भविष्यति इति। प्रचाराय प्रसाराय अस्माभिः प्रयासः विधेयः इति अस्मिन् श्लोके निगदितमस्ति। पुनः उच्चार्यते मया, संस्कृतस्य प्रसाराय कुरु संस्कृतभाषणं समक्षम् इह कर्तव्यं जनानां न हि संशयः। बोधमनेन लोकेषु ताम प्रत्येवं भविष्यति एषापि जीविता भाषा साम्प्रतमपि विद्यते। केचन जनाः संस्कृतस्य विषये कथयन्ति यत् मृतभाषा वर्तते संस्कृतम् इति। तेषां कृते अहं कथयामि अत्र यत् बोधमनेन लोकेषु तां प्रत्येवं भविष्यति एषापि जीविता भाषा साम्प्रतमपि विद्यते। वृथैव संस्कृतार्थं हि सर्वकारे परिश्रमः जनजागरणायैव कुर्युः वाचि परिश्रमः। यत् अस्मिन् श्लोके उच्यते यत् अस्माभिः एवं न चिन्तनीयः यत् सर्वकारेण किमपि परिश्रमः तत्र कारयिष्यते इति। एतत्तु जनजागरणस्य विषयः वर्तते। अस्माभिः जनजागरणार्थं किञ्चित् परिश्रमः विधेयः। तेन सर्वे संस्कृतज्ञाः संस्कृतभाषायां भाषमाणाः भविष्यन्ति। अग्रिमे श्लोके अपि एवमेव उच्यते, वाचो नरेषु वार्तान्या श्रवणे दुर्लभापि सा चिन्तयन्ते जना एवं न हि संस्कृतभारती। अत्र जनैः विचारः करणीयः यत् संस्कृतं दुर्लभा नास्ति, सर्वैः तत्र सम्भाषणीया। अग्रिमे श्लोके कारणं व्यवहारो हि वदने श्रवणे तथा पठने पाठने नैव संस्कृतं दरीदृश्यते। पद्धतिः विपरीतैषा माध्यमेन हि तेन तां पाठयन्ति न केचिद्धि संस्कृतेनैव कोविदाः। कथं प्राज्ञा भविष्यन्ति नायका नायिकाः तथा श्रवणस्य न संस्कारो बालकेषु हि विद्यते। यदि बालकेषु श्रवणस्य संस्कारो न भविष्यति तर्हि कथं प्राज्ञाः भविष्यन्ति बालकाः, कथञ्च ते अस्माकं नायकाः नायिकाः इति भविष्यन्ति। पूर्वं तु श्रवणस्य संस्कारो स्यात्, यतो हि विद्यायाः उपयोगिता अपि श्रवणमाध्यमेन एव भवति। पूर्वं श्रवणीयं तत्पश्चात् प्रयोगः करणीयः इति अस्मिन् श्लोके निगदितमस्ति। अग्रिमे श्लोके न्यूनता कुत्र मे बन्धो संस्कृतस्य हि दुःस्थितौ वीक्षे दूरीकुरु त्वन्तां सेवेध्वं खलु भारतीम्। तर्हि अद्य कविता पाठमाध्यमेन श्लोकानाम् उच्चारणेन मया संस्कृतभाषा कियत् सरला विद्यते, कियत् लालित्यं तत्र वर्तते, कथं प्रकारकी सुरभारती भाषा इयं विद्यते इति मया अत्र निगदितम्। आशासे यत् भवन्तः भवत्यः अत्र श्रुत्वा किञ्चित् परिश्रमः करिष्यन्ति, तेन संस्कृतस्य प्रचाराय प्रसाराय अस्माकं यदपि कर्तव्यं विद्यते तस्य लब्धिः भविष्यति। अधुना विरमामि अहम्। एकदा पुनः संस्कृतदिवसस्य शुभकामनाः भवतीभिः मया प्रदीयते। अधुना यावत् भवन्तः शृण्वन्तः आसन् डॉक्टर विजेन्द्रसिंहेन संस्कृतदिवसाधारिता संस्कृतवार्ताः। संस्कृतविशेषवार्तायाः अंको हि अयम् अधुना सम्पद्यते।